नम कृष्णाय नीलाय शिरिखण्डनिभाय च नमो नीलमयूघाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मसृजडाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः पौरुषगात्राय स्तूलरोमाय ते नमः नमो नित्यं क्षुधार्ताय नित्यतृप्ताय ते नमः नमो घोराय रौद्राय भीषणाय करालिने नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः सर्वभक्षाय बलिमुखा नमोऽ सूर्यपुत्र नमस्तेस्तु भास्कराय भयदायिने अधो दृष्टे नमस्तेस्तु संवत्तमोऽस्तु नमो मन्दगदे तुभ्यं निष्प्रभाय नमो नमः तपसा दग्धदेहाय नित्यं योगरदाय च ज्ञानचक्षुर्नमस्तेस्तु स्तु काश्यपात्मजसूनवे तुष्टो ददासि राज्यं त्वं क्रुद्धो हरसि तत्क्षणाद् देवासुरमनुष्याश्च दैन्यमाशु व्रजन्ति ते ब्रह्माशक्रोयमश्चैव मुनयः सप्ततारक राज्यभ्रष्टापदं तीह तव दृष्ट्यावलोकिता त्वयावलोकितास्तेऽभि नाशं यान्ति समूलद प्रसादं कुरु मे शौरे प्रणत्वा हि त्वमर्पिदः ॐ नमः